दशमस्कन्धः उत्तरार्धः 50th chapter from sloka 21. Sri Shuka Uvacha Sutastau Avishutya Madhavau Balogena Baliyasa Vrinot Dvajavaji Sarathi Suryanalo Vayuriva Bhrarenubihi Shri Shukovacha Jarasutastau Abhisritya Madhavo Mahalokena Baliyasa Vrinota Tasainyayana Dvajavaji Sarathi Suryanalo Vayuriva Bhrarenubihi Karnatala Dvaja Chinghitau Rathau Yantyo Hariramayor Vridhe Puratalaka Harnya Gopuram Samashitasam Mumuhusu Charditaha Parani kapayo mujamuhu Mukatil Vanavarsha Peditam Namalokya Surasurachitam Urjayachanga Sharasanotamam Nishangada Sandadhacharan Nitya Munjanchitabana Pugane Nigrandratan Kunjaravadipatine Nirantaram Yadvalalata Chakram Nakumbhakarino Nipetuhu Shoshvachara Vrikna Kandharaha Hata
दाश्वध्वजसूतनायकाः दातयः छिन्नभुजोरुकन्धराः निर्भिन्नकुम्भाकरिणो निपेतुः अनेकसोऽस्राश्रवर्णगन्धराः तथा दाश्वध्वजसूतनायकाः पलातयश्चिन्नभुजोरुकन्धराः सङ्किध्यमानद्विपदे भवाजिना सञ्चिद्यमानद्विपदे भवाजिना सञ्चिद्यमानद्विपदे भवाजिना इन्द्रप्रसूता शतशोऽसृगापगाः अङ्गप्रसूता शतशोऽसृगापगाः अङ्गप्रसूता शतशोऽसृगापगाः भुजाहयः पूरुषशीर्षकच्छपा भुजाहयः पूरुषशीर्षकच्छपा भुजाहयः पूरुषशीर्षकच्छपा द्विपद्वीपहयग्रहाकुलाः सञ्चिद्यमानद्विपदे भवाजिनाम् अङ्गप्रसूता शतशोऽसृगापगाः भुजाहयः पूरुषशीर्षकच्छपा अतद्विपद्वीपहयग्रहाकुलाः मीनानरकेशशैवला रङ्गायुधगुल्मसङ्कुलाः मृत्यूरिकावर्तभयानका मणिप्रवेकाभरणाश्मशार्कराः अक्षोरिकावर्तभयानका महामणिप्रवेकाभरणाश्मशर्कराः अक्षोरिकावर्तभयानका महामणिप्रवेकाभरणाश्मशर्कराः करोरवेगानरकेशशैवला धनस्तरङ्गायुधगुल्मसङ्कुलाः अक्षोरिकावर्तभयानका महामणिप्रवेकाभरणाश्मशर्कराः पिताभिरुभयावहा मृधे प्रवर्तिताभिरुभयावहा मृधे प्रवर्तिताभिरुभयावहा मृधे मनस्विनां हर्षकरीः परस्परम् मनस्विनां हर्षकरीः परस्परम् मनस्विनां हर्षकरीः परस्परम् विनिघ्नतारीन् मुसलेन दुर्मदान् विनिघ्नतारी मुसलेन दुर्मदान् विनिघ्नतारी मुसलेन दुर्मदान् संकर्षणेन अपरिमेय तेजसा सङ्कर्षणेन अपरिमेय तेजसा सङ्कर्षणेन अपरिमेय तेजसा प्रवर्तिताभिरुभयावहा मृधे मनस्विनां हर्षकरीः परस्परम् विनिघ्नतारीन् मुसलेन दुर्मदान् सङ्कर्षणेन अपरिमेय तेजसा फलन्तरङ्गार्णवदुर्गभैरवम् फलन्तदङ्गार्णवदुर्गभैरवम् फलन्तदङ्गार्णवदुर्गभैरवम् दुरन्तपारं मगधेन्द्रपालितम् दुरन्तपारं मगधेन्द्रपालितम् दुरन्तपारं मगधेन्द्रपालितम् प्रियं प्रणीतं वसुदेवपुत्रयोः स्वयं प्रणीतं वसुदेवपुत्रयोः स्वयं प्रणीतं वसुदेवपुत्रयोः क्रीडितं तज्जगदीशयोः परम् क्रीडितं तज्जगदीशयोः परम् विक्रीडितं तज्जगदीशयोः परम् फलं तदङ्गार्णवदुर्गभैरवम् दुरन्तपारं मगधेन्द्रपालितम् क्षयं प्रणीतं वसुदेवपुत्रयोः विक्रीडितं तज्जगदीशयोः परम् भवान्तं भुवनत्रयस्य यः
सिद्ध्युद्भवान्तं भुवनत्रयस्य यः सिद्ध्युद्भवान्तं भुवनत्रयस्य यः समीहते अनन्तगुणस्वलीलया समीहतेऽनन्तगुणस्वलीलया समीहतेऽनन्तगुणस्वलीलया मृगस्य चित्रं परपक्षनिग्रहः नरस्य चित्रं परपक्षनिग्रहः नरस्य चित्रं परपक्षनिग्रहः तथापि मर्त्यानुविधस्य वन्वर्ण्यते विमर्त्यानुविधस्य मन्यते तथा विमर्त्यानुविधस्य मन्यते स्थिरविभवान्तं भुवनत्रयस्य यः समीहतेऽनन्तगुणस्वलीलया नरस्य चित्रं परपक्षनिग्रहः तथा विमर्त्यानुविधस्य मन्यते हविरतं रामः जरासन्दं महाबलम् जग्राहविरथं रामः जरासन्धं महाबलम् जग्राहविरथं रामः जरासन्धं महाबलम् हतानीकावशिष्टा सिंहमिवौजसा हतानीकावशिष्टासुं सिंहसिंहमिवोजसा हतानीकावशिष्टासुं सिंहसिंहमिवोजसा जग्राहविरथं रामः जरासन्धं महाबलम् हतानीकावशिष्टासुं सिंहसिंहमिवोजसा विद्यमानं हतारातिं पाशे वारुणमानुषैः वज्रमानं हरारातिं पाशे वारुणमानुषैः वज्रमानं हरारातिं पाशे वारुणमानुषैः कारयामास गोविन्दः तेन कार्यचिकीर्षया वारयामास गोविन्दः तेन कार्यचिकीर्षया वारयामास गोविन्दः तेन कार्यचिकीर्षया वज्रमानं हरारातिं पाशे वारुणमानुषैः वारयामास गोविन्दः तेन कार्यचिकीर्षया लोकनाथाभ्यां क्रीडितो वीरसम्मतः लोकनाथाभ्यां क्रीडितो वीरसम्मतः समुक्तो लोकनाथाभ्यां क्रीडितो वीरसम्मतः उपनिकृतसङ्कल्पो वाक्तिः वारितः पतिराजभिः तपसेकृतसङ्कल्पो वारितः पतिराजभिः तपसेकृतसङ्कल्पो वारितः पतिराजभिः समुक्तो लोकनाथाभ्यां क्रीडितो वीरसम्मतः तपसेकृतसङ्कल्पो वारितः पतिराजभिः वाक्यैः पवित्रार्थपदैः नयनैः प्राकृतैरपि वाक्ये पवित्रार्थपदैः नयनैः प्राकृतैरपि वाक्ये पवित्रार्थपदैः नयनैः प्राकृतैरपि सकर्मबन्धप्राप्तोऽयं यदुभिस्ते पराभवः कर्मबन्धप्राप्तोऽयं यदुभिस्ते पराभवः स्वकर्मबन्धप्राप्तोऽयं यदुभिस्ते पराभवः वाक्ये पवित्रार्थपदैः नयनैः प्राकृतैरपि स्वकर्मबन्धप्राप्तोऽयं यदुभिस्ते पराभवः हितेषु सर्वानीकेषु नृपो बार्हद्रतस्तथा तेषु सर्वानीकेषु नृपो बार्हद्रतस्तथा हतेषु सर्वानीकेषु नृपो बार्हद्रतस्तथा उपेक्षितो भगवता मगधान् दुर्मणाययौ उपेक्षितो भगवता मगधान् दुर्मनाययो उपेक्षितो भगवता मगधान् दुर्मनाययो हतेषु सर्वानीकेषु नृपो बार्हद्रतस्तथा उपेक्षितो भगवता मगधान् दुर्मनाययो कुन्दोऽपि यक्षतबलो निस्तीर्णारिबलार्णवः मुकुन्दो निस्तीर्णारिबलार्णवः वीर्यमानः कुसुमैः मृदकैः अनुमोदितः वीर्यमानः कुसुमैः हृदयैः अनुमोदितः वीर्यमानः कुसुमैः हृदयैः अनुमोदितः
वृन्दावक्षितबलो निस्तीर्णादिबलार्णवः विलीयमानः कुसुमैः दशैर्नोदितः मातुरैरुपसङ्गम्य विज्वरैर्मुदितात्मभिः मातुरैरुपसङ्गम्य विज्वरैर्मुदितात्मभिः मातुरैरुपसङ्गम्य विज्वरैर्मुदितात्मभिः स्वकीयमानविजयस्तूतमागतवन्दिभिः उपगीयमानविजयस्तूतमागतवन्दिभिः उपगीयमानविजयस्तूतमागतवन्दिभिः मातुरैरुपसङ्गम्य विज्वरैर्मुदितात्मभिः उपगीयमानविजयस्तूतमागतवन्दिभिः शङ्खदुन्दुभयोनेदुः भेरीतुर्याण्यनेकशः वेणुमृदङ्गानि पुरं प्रविशति प्रभम् चित्तमार्गां हृष्टजनापताकाभिरलङ्कृताम् निर्दिष्टां ब्रह्मघोषेण कौतुकाबद्धतोरणा पूयमानो नारीभिः माल्यद्दधि अक्षताङ्कुरैः हेयमानो नारीभिः माल्यदध्यक्षताङ्कुरैः हेयमानो नारीभिः माल्यदध्यक्षताङ्कुरैः वीक्ष्यमानस्वस्नेहं प्रीत्युत्कलितलोचनैः विरेक्ष्यमाणस्वस्नेहं प्रीत्युत्कलितलोचनैः विरेक्ष्यमाणस्वस्नेहं प्रीत्युत्कलितलोचनैः हेयमानो नारीभिः माल्यदध्यक्षताङ्कुरैः विरेक्ष्यमाणस्वस्नेहं प्रीत्युत्कलितलोचनैः आयुधनगतं वित्तम् अनन्तं वीरभूषणम् आयोधनगतं वित्तम् अनन्तं वीरभूषणम् आयोधनगतं वित्तम् अनन्तं वीरभूषणम् यदुराजाय तत्सर्वम् आहृतं प्राशितत्प्रभुः यदुराजाय तत्सर्वमाहृतं प्रादिशत्प्रभुः यदुराजाय तत्सर्वमाहृतं प्रादिशत्प्रभुः आयोधनगतं वित्तम् अनन्तं वीरभूषणम् यदुराजाय तत्सर्वमाहृतं प्रादिशत्प्रभुः एवं सप्तदश कृत्वा तावत्यक्षौहिणी बलः एवं सप्तदश कृत्वा तावत्यक्षौहिणी बलः एवं सप्तदश कृत्वा तावत्यक्षौहिणी बलः युधे मागधो राजा यदुभिपृष्टपालितैः युधे मागधो राजा यदुभिपृष्टपालितैः युधे मागधो राजा यदुभिपृष्टपालितैः एवं सप्तदश कृत्वा तावत्यक्षौहिणी बलः युधे मागधो राजा यदुभिपृष्टपालितैः नक्षिण्वन् तद्बलं सर्वं वृष्टयः कृष्णतेजसा अक्षिण्वं सर्वं कृष्णयः कृष्णतेजसा अक्षिण्वं सर्वं कृष्णयः कृष्णतेजसा युधेषु स्वेष्वनीकेषु त्यक्तो यादविधन्नृपः अदेषु शेषनीकेषु त्यक्तो यादरिभिर्नृपः अदेषु शेषनीकेषु त्यक्तो यादरिभिर्नृपः अक्षिण्वं सद्बलं सर्वं कृष्णयः कृष्णतेजसा अदेषु शेषनीकेषु त्यक्तो यादरिभिर्नृपः
अष्टादशम संग्रामे आगामिनि तदन्तरा संग्रामे आगामिनि तदन्तरा संग्रामे आगामिनि तदन्तरा नारद प्रेषितो वीरः यवन प्रत्यदुष्यत नारद प्रेषितो वीरः यवन प्रत्यदृश्यत नारद प्रेषितो वीरः यवन प्रत्यदृश्यत अष्टादशम संग्रामे आगामिनि तदन्तरा नारद प्रेषितो वीरः यवन प्रत्यदृश्यत मथुरामेत्य तिस्त्रिदण्डे च कोटिभिः मथुरामेत्य सुधर्मोच्चकोटिभिः मथुरामेत्य सुधर्मोच्चकोटिभिः लोके च प्रतिद्वन्द्वो वृष्णे श्रुत्वात्मसंहितान् लोके च प्रतिद्वन्द्वो वृष्णे श्रुत्वात्मसंहितान् लोके च प्रतिद्वन्द्वो वृष्णे श्रुत्वात्मसंहितान् मथुरामेत्य सुधर्मोच्चकोटिभिः लोके च प्रतिद्वन्द्वो वृष्णे श्रुत्वात्मसंहितान् दृष्ट्वा चिन्तयत् कृष्णः सङ्कर्षण सहायवान् दृष्ट्वा चिन्तयत् कृष्णः सङ्कर्षण सहायवान् तं दृष्ट्वा चिन्तयत् कृष्णः सङ्कर्षण सहायवान् अहो यदूनां वृजिनं प्राप्तं युवयतो महत् अहो यदूनां वृजिनं प्राप्तं युवयतो महत् अहो यदूनां वृजिनं प्राप्तं युवयतो महत् तं दृष्ट्वा चिन्तयत् कृष्णः सङ्कर्षण सहायवान् अहो यदूनां वृजिनं प्राप्तं युवयतो महत् वयं निरुन्धे स्मान् अद्य तावन्महाबलः वयं निरुन्धे स्मान् अद्य तावन्महाबलः वयं निरुन्धे स्मान् अद्य तावन्महाबलः मागधोऽप्यद्यवाश्वो वा परश्वो वा आगमिष्यति मागधोऽप्यद्यवश्वो वा परश्वो वा आगमिष्यति मागधोऽप्यद्यवाश्वो वा परश्वो वा आगमिष्यति योऽयं निरुन्धे स्मान् अद्य तावन्महाबलः मागधोऽप्यद्यवाश्वो वा परश्वो वा आगमिष्यति भावयोर्युध्यतोरस्य यद्यागन्ताजरासितः आवयोर्युध्यतोरस्य युद्धागन्ताजरासुरः आवयोर्युध्यतोरस्य युद्धागन्ताजरासुरः वदिष्यत्यथवा नेष्यते स्वपुरं बलिम् वदिष्यत्यथवा नेष्यते स्वपुरं बले वदिष्यत्यथवा नेष्यते स्वपुरं बले आवयोर्युध्यतोरस्य युद्धागन्ताजरासुरः वदिष्यत्यथवा नेष्यते स्वपुरं बले अद्य विदास्यामो दुर्गं विपदा दुर्गमम् तस्मादद्य विधास्यामो दुर्गं त्रिपददुर्गमम् तस्मादद्य विधास्यामो दुर्गं त्रिपददुर्गमम् तत्र ज्ञातीन् समाधाय यवनं घातयामहे ज्ञातीन् समाधाय यवनं घातयामहे तत्र ज्ञातीन् समाधाय यवनं घातयामहे तस्मादद्य विधास्यामो दुर्गं त्रिपददुर्गमम् तत्र ज्ञातीन् समाधाय यवनं घातयामहे सम्बन्ध्य भगवान् दुर्गं 12 योजनम् सम्बन्ध्य भगवान् दुर्गं 12 योजनम् इति सम्बन्ध्य भगवान् दुर्गं 12 योजनम् अन्तःसमुद्रे नगरं कृष्णार्पितमचीकरत् अन्तःसमुद्रे नगरं कृष्णार्पितमचीकरत् अन्तःसमुद्रे नगरं कृष्णार्पितमचीकरत् इति सम्बन्ध्य भगवान् दुर्गं 12 योजनम् अन्तःसमुद्रे नगरं कृष्णार्पितमचीकरत् दृश्यते यत्र हित्वाष्ट्रं विज्ञानं शिल्पनैपुणम् दृश्यते यत्र हित्वाष्ट्रं विज्ञानं शिल्पनैपुणम् दृश्यते यत्र हित्वाष्ट्रं विज्ञानं शिल्पनैपुणम्
चत्वरवीथिभिः यथा वास्तु विनिर्मितम् चत्वरवीथिभिः यथा वास्तु विनिर्मितम् चत्वरवीथिभिः यथा वास्तु विनिर्मितम् दृश्यते यत्र यत्त्वाचं विज्ञानं शिल्पनैपुणम् चत्वरवीथिभिः यथा वास्तु विनिर्मितम् सुरद्रुमलत उद्यान विचित्र उपवनान्वितम् हेमशृङ्गैः विस्पृग्भिः स्फाटिकहट्टालगोपुरैः राजचारकुटैकोष्टैः हेमकुम्भैरलङ्कृतैः चित्रकूटे गृहैर्हेमैः महामरकतस्थलैः वास्तोत्पत्तीनां च गृहैः वलभिभिश्च निर्मितम् चातुर्वर्ण्यजनाकीर्णं यदुदेव गृहोल्लसत् पारिजातं च महेन्द्र प्रागिनोधरेः वस्थितो मर्त्यो मर्त्यधर्मैः न युज्यते कर्णान् वरुणो हयान् शुक्लान् मनोजवान् मुक्तौ निधिपतिः कोशान् लोकपालो निजोदयान् श्यामैकवर्णान् वरुणो हयान् शुक्लान् मनोजवान् अष्टोऽधिपतिर्गोषान् लोकपालो निजोदयान् भगवता दत्तम् आधिपत्यं स्वसिद्धये भगवता दत्तम् आधिपत्यं स्वसिद्धये भगवता दत्तम् आधिपत्यं स्वसिद्धये सर्वं प्रत्यर्पयामासुः हरो भूमिगते नृप सर्वं प्रत्यर्पयामासुः हरो भूमिगते नृप सर्वं प्रत्यर्पयामासुः हरो भूमिगते नृप भगवता दत्तम् आधिपत्यं स्वसिद्धये सर्वं प्रत्यर्पयामासुः हरो भूमिगते नृप योगप्रभावेण नीत्वा सर्वजनं हरिः योगप्रभावेण नीत्वा सर्वजनं हरिः तद्योगप्रभावेण नीत्वा सर्वजनं हरिः प्रजापालेन रामेण कृष्णस्त्वमनुमन्त्रितः प्रजापालेन रामेण कृष्णः समनुमन्त्रितः प्रजापालेन रामेण कृष्णः समनुमन्त्रितः
निर्जगामपुरद्वारात् पद्ममालीनिरायुधः निर्जगामपुरद्वारात् पद्ममालीनिरायुधः निर्जगामपुरद्वारात् पद्ममालीनिरायुधः सर्वयागप्रभावेण भूत्वा सर्वजनं हरेः प्रजापालेन रामेण कृष्णः समनुमन्त्रितः निर्जगामपुरद्वारात् पद्ममालीनिरायुधः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे करार्धे निवेशनं नाम पञ्चशतमोऽध्यायः दुर्गनिवेशनं नाम पञ्चशतमोऽध्यायः दुर्गनिवेशनं नाम